वेलकम टू ईपीजी पाठशाला भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि अहं विष्णुनम्बूद्रिः पञ्चमं पत्रं लघुशब्देन्दुशेखरे सन्धिपञ्चकम् अस्मिन् पाठे प्राधान्येन अन्तादिवच्च इति सूत्रं तदर्थः अनेन सूत्रेण प्रातिपदिकत्वप्रत्ययत्वादयो धर्माः एव अतिदिश्यन्त इति वर्णधर्माः नातिदिश्यन्त इत्यत्र किं प्रमाणमिति स्थानिवद्भावेन सूत्रमिदं गतार्थं वा इति एकादेशं प्रति पूर्वपरयोः प्रत्येकं स्थानित्वमस्ति वा इति तथा प्रार्थ्यति इत्यादौ रेफस्य विसर्गः कथं न इत्यादयः विषयाः मुख्यतया पठ्यन्ते अन्तादिवच्च उपाऋच्छति इत्यत्र उपसर्गादृतिधातौ उरण्डिरपरः इति सूत्राभ्याम् आर् इति वृद्धौ एकादेशे उपार्च्छति इति रूपं सिद्ध्यति तत्र आर् इत्येकादेशः पूर्वपरयोः स्थाने कृतः पूर्वस्य वा परस्य वा अवयवः इति जिज्ञासायाम् इदं सूत्रम् अन्तादिवच्च इति सूत्रं कौमुद्याम् उपन्यस्य व्याख्यातं तथा हि एकः पूर्वपरयोः इत्यधिकारसूत्रं विद्यते तदिह अनुवर्तते अन्तादिवच्च इत्यत्र अन्त आदि इति पदद्वयं विद्यते पूर्वपरयोः इत्यत्र पूर्वापर इति वर्तते तथा च यथासङ्ख्यमनुदेशसमानाम् इति परिभाषा अत्र प्रवर्तते तथा च पूर्वस्य अन्तवत् परस्य आदिवत् इति यथासङ्ख्यम् अन्वयः अन्त आदिशब्दाभ्याम् एकादेशस्य स्थानिनौ गृह्येते ययोः वर्णयोः स्थाने एकादेशः कर्तव्यः तयोः वर्णयोः आदिः अन्तः इत्येव पूर्वपरशब्दौ तद्घटितसमुदायपरौ यथा प्रकृते उपा ऋच्छति इत्यत्र उपा इति पूर्वम् ऋच्छति इति परम् उपा इत्यस्य अन्तवर्णः अकारः अन्तावयवः अकारः ऋच्छति इत्यत्र आदिः ऋकारः एवञ्च पूर्वपरयोः उप ऋच्छति इत्यनयोः यः अन्तः अकारः यः आदिः ऋकारः इत्येव एवञ्च अन्तादिवच्च इति सूत्रस्य योऽयमेकादेशः एकः पूर्वपरयोः इत्यनेन यः एकः भवति आदेशः सः पूर्वस्य समुदायस्य अन्तवत् भवति परस्य समुदायस्य आदिवत् भवति इत्येवम् अनेन सूत्रेण अतिदेशक्रियते एकादेशात् प्राक् एकादेशस्थानि घटितस्य पूर्वसमुदायस्य परसमुदायस्य च ये प्रातिपदिकत्वसुबन्तत्वप्रत्ययत्वादयः व्यवहाराः ते व्यवहाराः एकादेशे कृते तदन्तपूर्वसमुदायस्य तदादिपरसमुदायस्य च भवन्ति इत्येवम् अनेन सूत्रेण अतिदिश्यते एकादेशस्थानिनौ यौ वर्णौ इत्युक्ते उप ऋच्छति इत्यत्र अकारः ऋकारः यौ वर्णौ तन्मात्रवृत्तिधर्माणाम् एकादेशे अतिदेशार्थं न इदं सूत्रम् एतत् मनसि धर्तव्यम् राम औ इति स्थिते अकार औकारयोः स्थाने वृद्धिरेचि इति सूत्रेण औकारे एकादेशे राम औ इति जायते अत्र औकारस्य सुप्तं विद्यते राम इत्यस्य एकदेशविकृतम् अनन्यवत् इति न्यायेन प्रकृतित्वं विद्यते एतच्च अतिदेशेन लभ्यते
सुप्तम् औगारस्य सुप्तम् अतिदेशेन लभ्यते। राम इत्यकारस्य औ इति प्रत्ययस्य यः औकारः तयोः स्थाने इदानीं वृद्धिसंज्ञकः औकारः आदेशः कृतः। सः आदेशः परस्य औप्रत्ययस्य आदिवत् भवति। इत्युक्ते अस्मिन् औकारे आदेशे औकारस्य यः परः स्थानी औकारः तदवयवकः यः परः समुदायः औकारः औप्रत्ययः तस्मिन् विद्यमानं सूप्तम् अधिदिश्यते। राम इति पूर्वभागे एकदेशविकृतमनन्यवत् इति न्यायेन प्रकृतित्वमपि अधिदिश्यते। यस्मात् सुप्रत्ययः विहितः इत्युक्ते प्रकृते राम इत्यस्मात् औप्रत्ययः विहितः तदादितदन्तसमुदायस्य नाम राम औ इति तदादितदन्तसमुदायः तस्य समुदायस्य विहिता पदसंज्ञा इदानीं राम औ इत्यत्र राम इति शब्दे प्रकृतित्वम् औ औकारस्य सुप्तञ्च विना न सिध्यति। तस्मात् औ इत्यत्र सुप्तम् अतिदेष्टव्यं राम इत्यत्र प्रकृतित्वम् अतिदेष्टव्यं तथा च राम औ इति समुदायस्य इदानीं पदत्वं सिध्यति। इदानीम् उक्तं वर्णमात्रवृत्तिधर्माः अनेन सूत्रेण नातिदिश्यन्ते किन्तु अन्धघटित पूर्वसमुदाये आदिघटितपरसमुदाये च ये प्रातिपदिकत्वप्रत्ययत्वादयः धर्माः ते अतिदिश्यन्ते इत्युक्तम्। किमर्थं तथा स्वीकारः इति चेत् अन्यथा दोषः स्यात्, खट्वाभिः इत्यादौ दोषः स्यात्। तथा हि पूर्वपरशब्दाभ्याम् एकादेशस्थानिनोः वर्णयोः ग्रहणे इदानीं खट्वशब्दात् टापि खट्व आ इति स्थिते अकस्सवर्णे दीर्घः इति सूत्रेण अकारटापोः स्थाने आकारे एकादेशे कृते ततः तृतीया बहुवचने भिस्प्रत्यये खट्वा भिस् इति स्थिते एकादेशस्य आकारस्य खट्वा इति आकारस्य अकारवद्भावेन अतोभिस ऐस् इति ऐसादेशः प्राप्नोति इति दोषः। तस्मात् वर्णमात्रवृत्तिधर्माः नादिदिश्यन्ते किन्तु तदवयवकसमुदाये विद्यमानाः प्रातिपदिकत्वादयः धर्माः अतिदिश्यन्ते। एवमेव अयजे इन्द्रम् इत्यत्र यजधातोः लङि उत्तमपुरुषैकवचने आत्मनेपदे अयजे इति रूपम्। तत्र अयज इ उत्तमपुरुषैकवचनप्रत्ययः इट् अयज इ इति स्थिते आद्गुणः इति सूत्रेण अय गुणे एकादेशे अयजे इति जाते। तस्य एकारस्य इदानीम् अने अन्तादिवच्च इति सूत्रेण यदि तस्मिन् एकारे तत्स्थानिनः इकारस्य इकारत्वरूपधर्मः इति अधिदिश्येत तर्हि इकारवद्भावे सति एकारस्य इकारवद्भावे सति अयजे इति शब्दात् इन्द्रशब्दे परे इन्द्रशब्दस्थेन इकारेण सवर्णदीर्घः प्राप्नोति। एकारः इकारवद्भवति इति यदि स्वीक्रियते तर्हि इकारस्य इकारे परे सवर्णदीर्घः प्राप्नोति। अस्य सूत्रस्य ईदृशार्थस्वीकारे इत्युक्ते वर्णमात्रवृत्तिधर्माणाम् अतिदेशः अत्र न अनेन सूत्रेण न क्रियते किन्तु प्रातिपदिकत्वसुबन्धत्वादयः धर्माः अतिदिश्यन्ते इत्येवं स्वीकारे किं प्रमाणम् इति चेत् षत्वतुकोरसिद्धः इति सूत्रेण तुकि कर्तव्ये एकादेशशास्त्रमसिद्धम् इति वचनमस्ति। षत्वतुकोरसिद्धः इति सूत्रं तत्सूत्रमेव प्रमाणम्। तुकि कर्तव्ये एकादेशशास्त्रमसिद्धम् इति असिद्धवचनमेव
तादृशार्थस्वीकारे प्रमाणं तत्कथम् इति पश्यामः। अधि इत्युपसर्गपूर्वक इणधातोः लेपि परे अधि इण लेप् इत्यवस्थायाम् अनुबन्धलोपे अधि इ य इति स्थिते अधि इति इत्यत्रत्यः यः इकारः धातोः यः इकारः तयोः इकारयोः स्थाने अकस्सवर्णे दीर्घः इति सूत्रेण ईकारे एकादेशे कृते अध् ई य इत्यवस्थायाम् एकादेशस्य ईकारस्य अन्तादिवच्च इति सूत्रेण यदि वर्णधर्माः अतिदिश्यन्ते तर्हि ईकारस्य स्थाने कृतः यः ईकारादेशः तस्मिन् ईकारे इकारवद्भावः इकारवत्त्वम् अतिदिश्यते तथा च इकारे यत् ह्रस्वत्वं वर्तते तदिदानीम् ईकारे स्थानिनि विद्यमानं ह्रस्वत्वं वर्णधर्मः यदि एकादेशे ईकारे अनेन सूत्रेण यदि अतिदेष्टुं शक्यते तर्हि ह्रस्वस्य पितिकृति तुक् इति सूत्रेण तुगागमसिद्ध्यत्येव तथा च अधीत्य इति रूपं सिद्ध्यति एवं स्वतः यदि सिद्ध्यति तर्हि तुक् सिद्ध्यर्थं किमर्थम् एकादेशशास्त्रस्य षत्वे तुकि च कर्तव्ये एकादेशशास्त्रम् असिद्धम् इति किमर्थं विहितम्। तस्मात् ज्ञायते वर्णधर्मः ह्रस्वत्वादयः वर्णधर्माः एकादेशे अतिदेष्टुं न शक्यन्ते इति। किञ्च वर्णाश्रये च अन्तादिवत्त्वप्रतिषेधो वक्तव्यः न वा अतादृप्यादिदेशाद् इति वार्तिकं विद्यते अस्मिन्नेव सूत्रे। वर्णाश्रये च अन्तादिवत्त्वप्रतिषेधो वक्तव्यः न वा अतादृप्या अतिदेशात् इति वार्तिकम्। तत्र अतादृप्यातिदेशात् इति हेतुमुक्त्वा अन्तादिवत्त्वप्रतिषेधः वर्णाश्रये न वक्तव्यः इति तत्र समाधानम् उक्तम्। अतादृप्यातिदेशात् इति यत् कथितं तदपि अत्र प्रमाणम्। कुतः अतादृप्यादिदेशादित्यस्य अन्तादिवर्णमात्रवृत्तिधर्म अनतिदेशादित्यर्थः। अथ अन्तादिवच्च इति सूत्रस्य यद्यत्फलं तत्सर्वं स्थानिवद्भावेनापि सिद्ध्यति इति कश्चन आक्षेपः। अन्तादिवच्च इति सूत्रं माभूत् स्थानिवदादेशः इति स्थानिवद्भावः विधीयते खलु तेनैव इदं सूत्रं गतार्थम् इति। यथा क्षीरपेण इत्यादौ क्षीरपशब्दात् तृतीयैकवचने टाङ्गसिंहसामिनात् स्याः इति सूत्रेण इनादेशे क्षीरप इन इति स्थिते तत्र आद्गुणः इति सूत्रेण गुणे एकारे एकादेशे क्षीरप् ए न इति जाते एकादेशस्य पूर्वान्तवद्भावेन क्षीरपे इत्यत्र एकाद्युत्तरपदत्वं विद्यते। इदानीं क्षीरप् इति वर्तते एकारः वर्तते अनन्तरं न इति। यदि एकारः एकादेशः यदि पूर्वान्तः यदि न भवति तर्हि क्षीरप् इति भवति तथा च उत्तरपदं प् इति भवति एकाच्च न भवति। तस्मात् एकारस्य पूर्वान्तवद्भावः आश्रीयते चेत् क्षीरपे इत्यत्र एकाद्युत्तरपदत्वं भवति इति कृत्वा एकाद्युत्तरपदेणः इति सूत्रेण तत्र णत्वं सिद्ध्यति क्षीरपेण इति सिद्ध्यति। यदि अन्तादिवच्च इति सूत्रं न स्यात् तर्हि स्थानिवद्भावेन एतद् आनेयं भवति क्षीरप् इत्यस्य एकादुत्तरपदत्वं स्थानिवद्भावेन सम्पादनीयम्। परन्तु अनल्विधौ इति निषेधात् स्थानिवद्भावः आश्रयितुं न शक्यते। कुतः एकादुत्तरपदेणः इति णत्वविधौ कर्तव्ये खलु णत्वविध्यर्थं खलु स्थानिवद्भावः आश्रयणीयः। स च णत्वविधिः अल्विधिर्भवति कुतः तत्र अप्राधान्येन अल आश्रीयते एकाच् इति। किञ्च
भवतु अनल्विधाविति निषेधः भवतु यथा कथञ्चित् स्थानिवद्भावः अस्ति इति स्वीक्रियमाणेपि तत्र स्थानिवद्भावः वस्तुतः अनल्विधौ इति प्रतिषेधः न सङ्गच्छते इत्येव न स्थानिवद्भावोऽपि न सङ्गच्छते स्थानिवदादेशः इति सूत्रेण स्थानिवद्भावः प्राप्नोति चेत् खलु अनल्विधौ इति तन्निषेधः स्थानिवद्भावः एव अत्र न सिद्ध्यति कुतः एकादेशनिरूपितं स्थानित्वं कस्य वर्तते क्षीरप इन इति स्थिते अकारः इकारः एतदुभयसमुदाये अकार इकारसमुदाये स्थानित्वं विद्यते न तु क्षीरप इति समुदाये एकं स्थानित्वं इन इत्यत्र अन्यत् स्थानित्वम् एवं नास्ति साक्षात् स्थानित्वं तत्र अवर्णात् अजिबरे पूर्वपरयोः गुणः एकादेशः इति एकारः आदेशः एकारस्य स्थानित्वम् अकारे विद्यते अस्तु आनुमानिकस्थान्यादेशभावः अङ्गीक्रियते खलु इति चेत् भवति आनुमानिकस्थान्यादेशभावः कयोः भवति क्षीरप इन इति समुदायः क्षीरपेन इति आदेशसमुदायः तत्र क्षीरप इन इति क्षीरप इन इति आनुमानिकः स्थानी भवति क्षीरपेन इति आनुमानिकः आदेशो भवति तत्र क्षीरप इति इति समुदायस्य आनुमानिकस्थानित्वं पृथक् अस्ति इन इति समुदायस्य आनुमानिकसमुदायस्य पृथक् स्थानित्वमस्ति एवं नास्ति क्षीरप इन इति समुदायस्य स्थानित्वं तत्र भवति आनुमानिकं वा भवतु तस्मात् स्थानिवद्भावः एव आश्रयितुं न शक्यते इति किञ्च अनेन सूत्रेण लभ्यः अर्थः अन्तादिवच्च इति सूत्रेण यः अर्थः सम्पाद्यः सः अर्थः यदि स्थानिवद्भावेन सिद्ध्यति तर्हि भियो हेतुभये शुक् इति शुगागमविधायकसूत्रं विद्यते तत्र भियः इति निर्देशः नोपपद्येत कथं भियः इत्यत्र ईकारान्तस्य भीधातोः शुगागमः इत्यर्थः आवश्यकः अन्यथा भापयते इत्यादौ शुक् प्राप्नोति भीषयति इत्यादिस्थले एव यदा भीधातुः ईकारान्तः भवति तदानीमेव शुगागमः इष्यते तस्मात् भियो हेतुभये शुक् इति सूत्रे ईकारान्तात् भियः ईकारान्तस्य भीधातोः शुगागमः इति कश्चन अर्थः आवश्यकः स च अर्थः भाष्यकृता ईकारप्रश्लेषेण साधितः भी ई इति ईकारान्तः भी इत्येवम् ईकारः तत्र प्रश्लिष्टः एवञ्च प्रश्लिष्टेकारविशिष्टः यः भी शब्दः ततः षष्ठीविभक्तौ भी ङस् इति स्थिते अजिष्णुधातु भ्रुवां युवो युवोरियङ् वङौ इति सूत्रेण इयङादेशे भियः इति रूपम् इति भाष्यकृतः अभिप्रायः न तु केवलः यः भी धातुः भी इति ईकारान्तः धातुः ततः ङसि भियः इति न भी ई इति ईकारेण सह सन्धिं कृत्वा यः भी इति ईकारान्तशब्दसिद्ध्यति ततः ङसि ङसि इयङादेशे भियः इति रूपमिति अत्र भी इति ईकारान्तः धातुः अनन्तरम् ईकारः ईकारान्तः भी धातुः इत्येतदर्थसिद्ध्यर्थं कश्चन अन्यः ईकारः अनयोः ईकारयोः स्थाने सवर्णदीर्घ ईकादेशे भी इति जातं ततः ङसि अचिष्णुधातुभ्रुवां युवङो युवोरियङुवङौ इत्यनेन इयङादेशः कथं सिद्ध्यति यतः भी इति इदानीम् एकादेशनिष्पन्न ईकारविशिष्टः भीशब्दः तस्य इदानीं धातुत्वं नास्ति तथा च अचिष्णुधातुभ्रुवां युवोरियङुवङौ इत्यनेन विहितः इयङ् न सिद्ध्येत् ततश्च भियः इति निर्देशो नोपपद्यते स्थानिवद्भावेन धातुत्वम्
अत्र आनेतुं न शक्यते कुतः तत्पूर्वोक्तवत् ईकारद्वय समुदाये स्थानिनि धातुत्वं नास्ति इति कृत्वा तथा भी ई इति आनुवानिक स्थाने समुदाये स्थाने समुदायेपि तत्र धातुत्वं नास्ति इति कृत्वा स्थाने उद्भावेन धातुत्वं आनीय इयङादेशः संपादयितुं न शक्यते तस्मात् ईदृशस्थले स्थानिवद्भावेन न सिद्ध्यतीति कृत्वा इष्टं न सिद्ध्यतीति कृत्वा अन्तादिवच्च इति सूत्रं भगवता पाणिनिना कृतं तथा च कृतैकादेशे भी इत्यत्र प्रश्लिष्टेकारविशिष्टे भी इत्यत्र पूर्वान्तवद्भावेन धातुत्वं सुलभं ततश्च अजिष्णुधातु भ्रुवामिति सूत्रेण इयङादेशोऽपि सिद्ध्यति भियः इति निर्देशोऽपि उपपद्यते एकादेशनिरूपितं स्थानित्वं यदि पूर्वपरयोः प्रत्येकं स्यात् पूर्वस्मिन् एकं स्थानित्वं परस्मिन् अन्यत् स्थानित्वम् इत्येवं स्थानित्वं प्रत्येकं प्रत्येकं यदि स्यात् तर्हि दोषः स्व अश्व स्वशब्दात् अश्वशब्दे परे तयोः समासे तत्र सन्धौ कृते स्वाश्व इति दीर्घैकादेशे कृते इदानीम् आनुमानिकं स्थानित्वं स्वशब्देऽप्यस्ति अश्वशब्देऽप्यस्ति पृथक् पृथक् अस्ति इति स्वीकारे स्वशब्दस्य यद्यद् विधीयते स्थानिनः तत्सर्वं कृतैकादेशस्य स्वाश्व इति आनुमानिक आदेशसमुदायस्यापि प्राप्नोति तथा च स्वादीरेरिणोः इति सूत्रेण स्वैरिन् इत्यत्र यथा ईरिन् शब्दे परे स्वशब्दात् ईरिन् शब्दे परे वृद्धिरेकादेशः प्राप्नुयात् तथैव स्वाश्वशब्दे स्थानिवद्भावेन स्वशब्दत्वम् आश्रित्य तत्र एकादेशः ईरिन् शब्दे परे एकादेशः वृद्धिः प्राप्नोति इति दोषः किञ्च यदि एकादेशस्थले स्थानिवद्भावमाश्रित्य अन्तादिवद्भावविधायकं सूत्रं त्यज्यते यदि स्थानिवद्भावेनैव इदं सूत्रं गतार्थं तर्हि अन्तादिवद्भावसूत्रं मास्तु तदा अन्यः कश्चन दोषः उभयत आश्रयणेन अन्तादिवत् इति अन्तादिवद्भावप्रतिषेधः उच्यते तदिदानीम् अन्तादिवच्च इति सूत्रं त्यक्त्वा यदि स्थानिवद्भावः यदि आश्रीयते तर्हि उभयत आश्रयणे न अन्तादिवत् इत्यस्य स्थाने उभयत आश्रयणे न स्थानिवत् इति वचनान्तरं कर्तव्यं भवति अन्यथा अभीयात् इत्यादि न सिद्ध्येत् अभीयात् इत्यस्य कथं सिद्धिः इति चेत् अभिपूर्वकस्य इणधातोः आशीर्लिङि प्रक्रियायां कृतायाम् अभि इण् यात् इति स्थिते सवर्णदीर्घैकादेशे अभीयात् इति जाते एतेर्लिङि इति सूत्रेण ह्रस्वः कर्तव्यः तत्र पूर्वान्तवद्भावेन अभी इत्यस्य उपसर्गत्वं परादिवद्भावेन ई इत्यस्य इण्त्वञ्च युगपत् सम्पादनीयम् यदा एवं युगपत् परादिवद्भावोऽपि पूर्वान्तवद्भावोऽपि सम्पादनीयः तदानीम् अन्तादिवच्च इति सूत्रस्य प्रवृत्तिः नास्ति इत्येवम् उभयत आश्रयणेन अन्तादिवद् इति वचनेन उच्यते तथा च अभीयादित्यत्र अन्तादिवच्च इति सूत्रस्य अप्रवृत्तौ एतेर्लिङि इति सूत्रस्यापि प्राप्त्यभावेन अभीयादिति इत्येव रूपम् इष्टं सिद्ध्यति अन्यथा अत्र अभियात् इति पूर्वान्तवद्भावेन तत्र एतेर्लिङि इति ह्रस्वः आपद्येत अस्तु इदानीम् अन्तादिवच्च इति सूत्रं मास्तु उभयत आश्रयणे नान्तादिवत् इति तत् प्रतिषेधोऽपि मास्तु स्थानिवद्भावः अस्तु उभयत आश्रयणे न स्थानिवत् इति स्थानिवद्भावप्रतिषेधं कुर्मः यत्र उभयत आश्रयणं भवति तत्र स्थानिवद्भावमेव प्रतिषेधामः इति चेत्
स्थानीयोद्भाव विषये उभयत आश्रयणे निषेधो वक्तुं न शक्यते, अनिष्टं स्यात्। तथा हि प्रा इत्यस्मात् अयगतौ इत्यस्य धातोः प्रा आयते इत्येवं स्थिते सवर्णदीर्घैकादेशे प्रायते इति रूपं जायते। तत्र उभयत आश्रयणे न स्थानिवत् इति यदि स्थानिवद्भावः प्रतिषिध्येत तर्हि अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावमाश्रित्य उपसर्गस्य आयतौ इत्यनेन कर्तव्यं लत्वं न सिद्ध्येत्। परनिमित्तः अच आदेशः आकारादेशः स्थानिवत् स्यात्। स्थानीभूतादचः पूर्वत्वेन दृष्टस्य प्रा इत्यत्र रेफस्य लत्वे कर्तव्ये लत्वे सति प्लायते इति रूपम् इष्यते, तत् न सिद्ध्येत् इति दोषः। इदानीम् उपसर्गादृतिधातौ इति सूत्रम्। अवर्णान्तादुपसर्गात् ऋकारादौ धातौ परे पूर्वपरयोः वृद्धिः एकादेश स्यात् इति सूत्रार्थः। प्रार्च्छति उपार्च्छति इत्यादि उदाहरणं प्रा ऋच्छति उपा ऋच्छति इति स्थिते अकार ऋकारयोः स्थाने उपसर्गादृति धातौ इति सूत्रेण एकादेशे रपरे आकारे कृते प्रार्च्छति उपार्च्छति इति सिद्ध्यति। तत्र एकादेशस्य पूर्वान्तवद्भावे सति प्रार्च्छति उपार्च्छति इत्येवं रेफान्तं पदं सम्पद्यते। ततश्च करवसानयोर्विसर्जनीयः इति सूत्रेण रेफस्य विसर्गः प्राप्नोति। परन्तु उभयथर्क्षु कर्तरिचर्षिदेवतयोः इत्यादि निर्देशात् उभयथा ऋक्षु इति स्थिते तत्रापि आद्गुणः इति गुणे एकादेशे रपरत्वे उभयथर्क्षु इति भवति। तत्रापि रेफस्य पूर्वान्तवद्भावेन उभयथर्क्षु इति भवति। तथा कर्तरिचर्षिदेवतयोः इत्यत्र च ऋषिदेवतयोः च ऋ इत्यत्र गुणे एकादेशे कृते रपरत्वे च चर्षि इति भवति। तत्र रेफस्य विसर्गः प्राप्नोति, परन्तु पाणिनिना विसर्गो न कृतः। तेन किं ज्ञायते, परपदस्थ ऋकारस्थानिकस्य रेफस्य पूर्वान्तवद्भावलब्धपदान्तत्वमादाय विसर्गः कर्तुं न शक्यते इति उभयथर्क्षु इत्यादि निर्देशादस्माभिरनुमीयते। अत्र असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषया परिहारः वक्तुं न शक्यते। अयं विषयः शेखरे विचारितः। तथा हि प्रा ऋच्छति इत्यादौ पदद्वयसम्बन्धिवर्णद्वयापेक्षत्वात् एकादेशः बहिरङ्गः। अन्तरङ्गे विसर्गे कर्तव्ये बहिरङ्गस्य एकादेशस्य असिद्धत्वात् रेफा अभावात् विसर्गो न भविष्यति इति वक्तव्यं तया परिभाषया। परन्तु इदं समाधानम् अत्र वक्तुं न शक्यते। कुतः, अत्र अन्तरङ्गबहिरङ्गभाव एव नास्ति। यथा एकादेशः पदद्वयसम्बन्धिवर्णद्वयापेक्षः, तथैव विसर्गोऽपि पदद्वयसम्बन्धिवर्णद्वयापेक्ष एव, तथा च उभावपि अन्तरङ्गौ अथवा उभावपि बहिरङ्गौ अथवा अनयोः अन्तरङ्गबहिरङ्गभाव एव नास्ति। तस्मात् सा परिभाषा अत्र आश्रयितुं न शक्यते, तया अत्र रेफस्य विसर्ग प्राप्तिः वारयितुं न शक्यते। किञ्च असिद्धपरिभाषा असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अत्र आश्रयितुं न शक्यते इत्यत्र अन्यदपि कारणं। वाह ऊठ् इति सूत्रेण ज्ञापिता भवति असिद्धपरिभाषा। सा परिभाषा खरवसानयोर्विसर्जनीयः इति त्रिपादीस्थे सूत्रे कथं प्रवर्तत इति चेत्, कार्यकालपक्षे वा यथोद्देशपक्षे वा, यथोद्देशपक्षे सप्तमाध्यायस्थपरिभाषास्थले त्रिपादीस्थेन अनेन विधिना उपस्थातव्यं। परन्तु त्रिपादीस्थस्य विधेः पूर्वत्रासिद्धमिति असिद्धत्वात् कथं तत्र उपस्थितिः न भवति।
तर्हि कार्यकालपक्षे सप्तमाध्यायस्था परिभाषा त्रिपादीं प्रति आगच्छेत्। तदपि न शक्यते, कुतः यद्यपि कार्यकालपक्षे इयं परिभाषा त्रिपाद्याम् उपस्थातुम् अर्हति तथापि व्यवस्था तु न भवति। यथाकथमपि एकस्य असिद्धत्वेन अभावे तन्निरूपितम् अन्तरङ्गत्वं वा बहिरङ्गत्वं वा अन्यस्य वक्तुं न शक्यते। एवञ्च प्रकृते उभयथर्क्षु कर्तरिचर्षिदेवतयोः इत्यादि निर्देशरूपज्ञापकमाश्रित्यैव तत्र प्रार्थ्यति इत्यादौ रेफस्य विसर्गप्राप्तिः वारणीया भवति। अत्र कश्चन प्रश्नः, प्रागृच्छति इत्यादि स्थले उपसर्गादृतिधातुः इत्यनेन एकादेशे रपरे आकारे कृते प्रार्थ्यति इति रूपं सिद्ध्यति, परन्तु प्रार्थ्यति इत्यत्र इति रूपमस्तु नाम ऋत्यकः इति सूत्रेण, ऋत्यकः इति सूत्रस्य कोऽर्थः पदान्ताः आकः ऋतिपरे प्रकृत्या स्युः ह्रस्वश्च वा इति। तेन सूत्रेण प्रार्थ्यति इत्यत्र प्रकृतिभावः प्राप्नोति इति चेत् अत्र समाधानम्, उपसर्गादृतिधातुः इति सूत्रे वस्तुतः धातुग्रहणं किमर्थम्? उपसर्गादृति इत्येव सूत्रमस्तु, उपसर्गाः क्रियायोगे, उपसर्गसंज्ञा क्रियायोगे एव खलु विधीयते। क्रियायोगः कदा भवति? धातोः प्रयोगे। तथा च उपसर्गेण धातुः आक्षिप्यते, तथा च उपसर्गादृति ऋकारादौ धातौ इत्यर्थः उपसर्गशब्दवशादेव लभ्यते। तर्हि धातुग्रहणं किमर्थम् इति चेत् तस्य अन्यत् प्रयोजनं विद्यते। उपसर्गादृति धातौ इति योगविभागः क्रियते, उपसर्गादृति इत्येको योगः, धातौ इति द्वितीयो योगः। किमर्थं द्वितीयो योगः इति चेत् उपसर्गादृति इत्यस्य अवर्णान्ताद् उपसर्गात् ऋकारादौ धातौ आक्षिप्तः धातुशब्दः ऋकारादौ धातौ परे पूर्वपरयोः वृद्धिरेकादेश स्यादित्युक्त्वा, अनन्तरं तत्रैव ऋत्यकः इत्यनेन यः पाक्षिकः प्रकृतिभावः प्राप्नोति तस्य बाधनाय पुनः वृद्धिः विधीयते धातौ इत्यनेन। एवं साधितं। तथा च प्रागृच्छति इत्यत्र उपसर्गादृति इति एकेन योगेन प्रार्थ्यति इति रूपं सिद्ध्यति, धातौ इति द्वितीयेन योगेन प्रकृतिभावः वार्यते। अथ अन्यः कश्चन विचारः, प्रगतः वृद्धः इत्यर्थे समासे कृते प्रावृद्धि इति स्थिते कथं सन्धिः कर्तव्यः? प्रा इति उपसर्गः, ऋध् इति धातुः, तथा च उपसर्गादृतिधातौ इत्यनेन अत्र वृद्धिः एकादेशो भवति वा? न भवति। कुतः? प्रगतः प्रावृद्धिः इत्यत्र प्रा इत्यस्य उपसर्गसंज्ञा अस्ति, परन्तु कां क्रियां प्रति इति द्रष्टव्यम्। यां क्रियां प्रति यस्य उपसर्गसंज्ञा तद्वाचके ऋकारादौ धातौ परे इति अत्र निष्कर्षः वर्तते। प्रकृते प्रगतः वृद्धः प्रर्धः इत्यत्र गमनक्रियानिरूपिता प्रशब्दस्य उपसर्गसंज्ञा, न तु ऋधिधातुवाच्यक्रियानिरूपिता, तथा च आद्गुणः इत्यनेन प्रर्धः इत्येव रूपं भवति, न तु प्रार्धः इति वृद्धिः। अथ अन्यत् सूत्रं, वासुप्याभिशलेः इति, उपसर्गादृतिधातु इत्यनन्तरसूत्रं वासुप्याभिशलेः इति। तेन सूत्रेण अवर्णान्तादुपसर्गात् ऋकारादौ सुब्धातौ परे पूर्वपरयोः वृद्धिः एकादेशो वा स्यादित्युच्यते। उदाहरणं, प्रा ऋषभीयति इति स्थिते विकल्पेन वृद्धौ प्रार्षभीयति, तदभावे गुणे प्रर्षभीयति इति रूपद्वयम्। अत्र सुब्धातुः ऋकारादौ सुब्धातौ इति कौमुद्यामर्थः उक्तः। अत्र सुब्धातुः इत्यस्य कोऽर्थः सुबन्तप्रकृतिकः धातुः इत्यर्थः। सुप आत्मनः केच् इत्यादिसूत्रैः सुबन्तात् विहिताः ये
क्यच् काम्यच् इत्यादयः प्रत्ययाः तदन्ताः धातवः सुब्धातवः। सुबन्ताद् क्यजादीन् प्रत्ययान् विधाय क्यजाद्यन्तानां सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञा विधीयते। तादृशाः धातवः अत्र परामृश्यते सुब्धातुशब्देन। यथा प्रार्थ्यति इत्यादौ ऋत्यकः इति प्रकृतिभावः प्राप्नोति इति प्रदर्शितं, धातौ इत्यनेन इति तत्र उपसर्गादृति धातौ इति योगविभागेन तद्वारणञ्च क्रियते, तथैव अत्रापि प्रकृतिभावः प्राप्नोति, तथैव वारणञ्च कार्यं प्रार्षभीयति इत्यादौ। इदानीमेकं वार्तिकं शकन्ध्वादिषु पररूपं वाच्यम् इति, तच्च पररूपं टेः परसव परवर्णस्य च स्थाने भवति इति च तत्र व्यवस्था विद्यते। तच्चटेः इति तत्र टिः नाम कः इति जिज्ञासायाम् अचोन्त्यादि टि इति सूत्रम् उपन्यस्तं कौमुद्यम्। अचां मध्ये यः अन्त्यः सः आदिः यस्य तत् इसंज्ञं स्यादिति सूत्रार्थः उक्तः। सूत्रे अचः इत्यस्य व्याख्यानं भवति अचां मध्ये इति। तत्कथमिति चेत् अचः इति निर्धारणे षष्ठी। यद्यपि निर्धारणं बहूनां समवधाने सम्भवति, तथा च सर्वत्र निर्धारणषष्ठ्यन्तं बहुवचनान्तमेव प्रयोक्तव्यमिति अस्ति, तथापि सौत्रत्वादत्र अचः इति निर्धारणषष्ठ्यन्तप्रयोगः एकवचने प्रयोगः न दोषाय इति समाधानमुच्यते। अन्त्यशब्दस्य अन्ते भवः अन्त्यः इत्यर्थः। अन्त्यादि अचोन्त्यादि अन्त्यादि इत्यत्र अन्त्यः आदिः यस्य तत् अन्त्यादि इत्येवं तत्र बहुव्रीहि समासः। अन्त्यशब्दः वस्तुतः अत्र अन्त्यशब्दः अवयववाची भवति, तथा च अवयववाचिनः शब्दस्य अवयविसापेक्षता विद्यते। कस्य अन्त्यः इत्येवं सर्वदा आकाङ्क्षा भवति, तथा च सापेक्षम् असमर्थवत् अवयविसापेक्षस्य अवयववाचिनशब्दस्य सापेक्षत्वात् असमर्थवत् इत्येवं सापेक्षम् असमर्थवत् इति न्यायेन असामर्थ्यात् आदिशब्देन असामर्थ्यात् समर्थपदविधिः इति च परिभाषितत्वात् कथं समासः आद्यन्त अन्त्यशब्दस्य आदिशब्देन कथं समासो भवति, यतः अन्त्यशब्दः अवयविसापेक्षः भवति इति कश्चन प्रश्नः विद्यते। अत्र उच्यते सापेक्षत्वात् असामर्थ्येऽपि यत्र गमकत्वं भवति तत्र समासः भवत्येव। नित्यसापेक्षस्थले असामर्थ्येऽपि समासः इष्यते, यथा देवदत्तस्य गुरुकुलम् इत्यादि। अस्तु, इदानीं शकन्ध्वादिषु पररूपं वाच्यम् इति पररूपैकादेशस्य किम् उदाहरणम् इति चेत् मार्तण्डः इति एकम् उदाहरणं। मृताण्डादागतः इत्यर्थे अण्प्रत्यये आदिवृद्धौ मार्ताण्डः इति रूपम्। यदा अण्प्रत्ययः उत्पद्यते तदानीमेव पररूपं भवति। विग्रहवाक्ये मृताण्डात् आगतः इत्यत्र मृत अण्डशब्दयोः सवर्णदीर्घ एव, न तु मृतण्डः इति। परन्तु यदा अण्प्रत्ययः उत्पद्यते मृताण्डशब्दात् मृत अण्ड अण् इत्यवस्थायां तद्धितोत्पत्तिः, अनन्तरं सन्धिश्च भवति, कृतसन्धिकात् तद्धितोत्पत्तिः, तत्र सन्धौ कर्तव्ये अत्र पररूपं भवति। सत्यं मार्तण्डः इति भवति। अत्र कश्चन संशयः, मार्त इत्यत्र तकारोत्तरवर्ती केवलः आकारः, कथम् अन्त्यादि भवति? तत्र मार्ता इत्यत्र केवलस्य आकारस्य टिसंज्ञा कथम् इति प्रश्नः। यः अन्त्यादि भवति सः खलु तस्य खलु टिसंज्ञा, अकारस्य अकार एव आदिः इत्येवं कथं? स एव तस्य आदिः कथं? ततश्च
शक्तिसंज्ञा कथम् इति प्रश्नः। अत्र उत्तरं व्यवदेशिवदेकस्मिन् इति न्यायेन एकस्मिन् वर्णे तदवयवकसमुदायत्वम् आरोप्य तथा व्यवहारः सम्भवति। व्याकरणे आरोपस्य आवश्यकता नास्ति इति तु नागेशस्य सिद्धान्तः। व्याकरणे आरोपं विना कथं तत्र निर्वाहः इति चेत् शब्दज्ञान अनुपाति वस्तुशून्यो विकल्पः इति पातंजल योगसूत्रानुसारेण विकल्पात्मकज्ञानं व्याकरणे अंगीक्रियते। अतएव एषवन्ध्यासुतो याति खपुष्पकृतशेखरः इत्यादि स्थले बाह्यार्थकत्व अभावेपि वन्ध्यासुतशब्दस्य वाच्यः कश्चन अर्थः बाह्यो नास्ति, अथापि तत्र आरोपोऽपि कर्तुं न शक्यते। तस्मात् तादृशस्थले विकल्पात्मकज्ञानम् आदायैव बौद्धमर्थम् आदायैव प्रातिपदिकत्वादि उपपादयितुं शक्यते। इदानीम् अन्यत् वार्तिकम् ओत्तोष्ठयोः समासे वा इति शकन्ध्वादिषु पररूपं वाच्यम् इत्यादीनि द्वित्राणि वार्तिकानि सन्ति। तत्र ओत्तोष्ठयोः समासे वा इति किञ्चन वार्तिकम्। अवर्णात् ओत्तोष्ठयोः अचि परे ओत्तोष्ठावयवे ओकारे परे इत्यर्थः। पूर्वपरवर्णघटिते अर्थात् अवर्ण ओकारघटिते समासे पररूपम् एकादेशो वा स्यात् इति वार्तिकस्य निष्कृष्टः अर्थः। उदाहरणं स्थूलोतुः स्थूलौतुः, स्थूलोष्ठः स्थूलौष्ठः। अत्र समासग्रहणं किमर्थमिति विचारितं शेखरे। तथा हि सामर्थ्यरहितस्थलेव व्यपेक्षासामर्थ्यस्थलेव अस्य वार्तिकस्य प्रवृत्तिः नेष्यते, तदर्थं समासग्रहणमिति वक्तव्यम्। परन्तु एकार्थीभावः कुत्र समासो भवति? यत्र एकार्थीभावः भवति तत्रैव तत्र समासो भवति। एकार्थीभाव अभावस्थले समर्थपदविधिः इति परिभाषायाः उपस्थिति नाम न समर्थपदविधिः इति परिभाषायाः उपस्थित्या अयमर्थः लभ्यते। यत्र सामर्थ्यमस्ति नाम एकार्थीभावरूपं सामर्थ्यं यत्र अस्ति पदोद्देश्यकविधिः तत्रैव प्रवर्तते, अथवा पदोद्देश्यकविधिषु समर्थपदविधिः इति परिभाषा उपतिष्ठते, तथा च एकार्थीभावरूपसामर्थ्य अभावे सः विधिः न प्रवर्तते। इदं वार्तिकं पदोद्देश्यकमेव खलु? ओत्तोष्ठयोः वा इत्यलम् ओदुशब्दम् ओष्ठशब्दञ्च उद्दिश्य खलु तत्र पररूपं विकल्पेन विधीयते। एकार्थीभावरूपं सामर्थ्यञ्च समासे एव सम्भवति, एवञ्च समासे इति प्रयोगं विना समासे एव अयं विधिः लभ्यते। किमर्थं समासग्रहणम् इति अत्र समाधानं, यद्यपि ओत्तोष्ठशब्दौ उद्दिश्य पररूपं विधीयते तथापि तावता ओत्तोष्ठयोः वा इति वाक्यस्य पदविधित्वं न सम्भवति। कुतः? पदविधित्वं नाम यत्र पदत्वेन वा सुबन्धत्वेन वा साक्षात् उद्देश्यत तत्रैव पदविधित्वं भवति, तत्रैव समर्थपरिभाषायाः उपस्थितिः। यत्र पदत्वेन वा सुबन्धत्वेन वा साक्षादुद्देश्यता नास्ति, किन्तु पदोद्देश्यकता भवतु नाम, परन्तु पदत्वेन पदं यत्र नोद्दिश्यते, सुबन्धत्वेन वा यत्र पदं नोद्दिश्यते, तादृशस्थले समर्थपरिभाषायाः उपस्थानं नाङ्गीक्रियते। यदि अङ्गीक्रियते तर्हि समासे अङ्गुलेयसङ्गः इति सूत्रे समासग्रहणं व्यर्थं स्यात्, अङ्गुलेयसङ्गः इत्यलं। तस्मात् समासेऽङ्गुलेयसङ्गः इत्यत्र समासग्रहणमेव तत्र ज्ञापकम्। साक्षात् पदत्वेन वा सुबन्धत्वेन वा उद्देश्यता यत्र तत्रैव परिभाषा समर्थपरिभाषायाः उपस्थितिः इत्यत्र। प्रकृते ओत्तोष्ठयोः इत्यत्र पदत्वेन वा सुबन्धत्वेन वा साक्षात् उद्देश्यता नास्ति इति कृत्वा समासे एव एतद्वार्तिकविहितं कार्यं भवतु इत्येतदर्थं समासग्रहणम् आवश्यकमेव इति लब्धम्। इदानीं तस्य परमाम्रेडितम् इति सूत्रम्।
आम्रेडित संज्ञा विधायकं सूत्रम्। अष्टमाध्याये सर्वस्य द्वे इति द्वित्वाधिकारीय सूत्रेण यदा द्वित्वं क्रियते तदा तस्मिन् द्विरुक्त समुदाये परस्य आम्रेडित संज्ञा भवति। अत्र सूत्रे तस्य परम इति प्रयोगः कथम्? परशब्दः दिग्वाचकः खलु, तथा च अन्यारादितरर्थे दिक्शब्द अञ्चोत्तरपदाजाहियुक्ते इति सूत्रेण तस्मात् परम् इति किल भाव्यम् इति चेदत्र वदन्ति, तस्य परमाम्रेडितमिति सूत्रे तस्य परमिति सूत्रकारप्रयोगादेव ज्ञायते। अवयववाची परशब्दः वर्तते, तद्योगे षष्ठी साधुः इति भवतु। सर्वस्य द्वे परमाम्रेडितम् इत्येव सूत्रमस्तु, तस्य इति पदं किमर्थम्? द्वे इति पदमनुवर्त्य षष्ठ्यन्ततया विपरिणमय्य द्वयोः परमाम्रेडितसंज्ञं स्यादिति सूत्रार्थः सिद्ध्यति खलु इति चेत्, सर्वस्य स्पष्टार्थमेव तस्य ग्रहणं, यथा तस्य लोपः इत्यत्र न अन्य इत्युक्ते अत्र तस्य पदं स्पष्टार्थम्। सर्वस्य द्वे इत्यस्मिन् प्रकरणे किमर्थम् आम्रेडितसंज्ञा विहिता इति चेत्, अस्मिन् प्रकरणे विहिता संज्ञा अस्मिन् प्रकरणे प्रकरणे विहिता द्वित्वविषयक विषयिका भवति इति ततः ज्ञातुं शक्यते। तस्मात् अन्यत्र षष्ठाध्याये द्वित्वं विधीयते, अष्टमाध्याये अन्ते वर्णद्वित्वं विधीयते, तादृशस्थले तत्र आम्रेडितसंज्ञा नास्ति। किन्तु सर्वस्य द्वे इत्यस्मिन् प्रकरणे यदा द्वित्वं प्रकरणे यद् द्वित्वं विहितं तत्र द्विरुक्तस्य परम् आम्रेडितसंज्ञं भवति इत्येवम्।